श्रीशैलेशदयापात्रं भक्त्यादिकुमारनवं यतीन्द्रप्रणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मं व्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। अस्मद्गुरुभ्यो नमः। परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्वेदान्तदेशिकैः अनुगृहीता गीतार्थसंग्रह रक्षा तत्पूर्वं गीतार्थसंग्रह रक्षायाः अनुसन्धानात् पूर्वं भगवद्यामुनाचार्यैः अनुगृहीतः गीतार्थसंग्रहः तस्य उच्चारणम् अनुच्चारणं च। नमो नमो यामुनाय यामुनाय नमो नमः। नमो नमो यामुनाय यामुनाय नमो नमः। नमो चिन्त्याद्भुताक्लिष्टज्ञानवैराग्यराशये नाथाय मुनये गाध भगवद्भक्तिसिन्धवे यत्पदाम्भोरुहध्यानविध्वस्ताशेषकल्मषः वस्तुतामुपयातोऽहं यामुनेयं नमामि तम्। ஒரு லைன்ல சொல்லலாம். स्वधर्मज्ञानवैराग्यसाध्यभक्त्येकगोचरः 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 नारायणः परं ब्रह्म गीताशास्त्रे समीरितः नारायणः परं ब्रह्म गीताशास्त्रे समीरितः नारायणः परं ब्रह्म गीताशास्त्रे समीरितः ज्ञानकर्मात्मिके निष्ठे योगलक्ष्ये सुसंस्कृते ज्ञानकर्मात्मिके निष्ठे योगलक्ष्ये सुसंस्कृते ज्ञानकर्मात्मिके निष्ठे योगलक्ष्ये सुसंस्कृते ज्ञानकर्मात्मिके निष्ठे योगलक्ष्ये सुसंस्कृते आत्मानुभूतिसिद्ध्यर्थे पूर्वषट्केन चोदिते आत्मानुभूतिसिद्ध्यर्थे पूर्वषट्केन चोदिते आत्मानुभूतिसिद्ध्यर्थे पूर्वषट्केन चोदिते आत्मानुभूतिसिद्ध्यर्थे पूर्वषट्केन चोदिते मध्यमे भगवत्तत्त्वयाथात्म्यावाप्तिसिद्धये भगवत्तत्त्वयाथात्म्यावाप्तिसिद्धये मध्यमे भगवत्तत्त्वयाथात्म्यावाप्तिसिद्धये मध्यमे भगवत्तत्त्वयाथात्म्यावाप्तिसिद्धये ज्ञानकर्माभिनिर्वर्त्यो भक्तियोगः प्रकीर्तितः ज्ञानकर्माभिनिर्वर्त्यो ज्ञानकर्माभिनिर्वर्त्यो भक्तियोगः प्रकीर्तितः ज्ञानकर्माभिनिर्वर्त्यो भक्तियोगः प्रकीर्तितः ज्ञानकर्माभिनिर्वर्त्यो भक्तियोगः प्रकीर्तितः प्रधानपुरुषव्यक्तसर्वेश्वरविवेचनम् प्रधानपुरुषव्यक्तसर्वेश्वरविवेचनम् कर्मधीर्भक्तिरित्यादिः पूर्वशेषोऽन्तिमोदितः कर्मधीर्भक्तिरित्यादिः पूर्वशेषोऽन्तिमोदितः कर्मधीर्भक्तिरित्यादिः पूर्वशेषोऽन्तिमोदितः कर्मधीर्भक्तिरित्यादिः पूर्वशेषोऽन्तिमोदितः अस्थानस्नेहकारुण्यधर्माधर्मधियाकुलम् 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 पार्थं प्रपन्नमुद्दिश्य शास्त्रावतरणं कृतम् पार्थं प्रपन्नमुद्दिश्य शास्त्रावतरणं कृतम् ಬರ್ತಾ ಇಲ್ಲಿ ಗೇಟ್ ಹಾಕ್ಬಿಡು प्रपन्नमुद्दिश्य शास्त्रावतरणं कृतम्
पार्थं प्रपन्नमुद्दिश्य हा। शास्त्रावतरणं कृतम् नित्यात्मा संगकर्मेह गोचरा सांख्ययोगधीः नित्यात्मा संगकर्मे अच्छा, ಕೆಳಗಡೆನೇ ಇರ್ಲಿ ಬಿಡು, ಅಲ್ಲಿ ಬೇಡ. ಸಾಂಖ್ಯಯೋಗಧೀಃ ಹಂಗೆ ಇರ್ಲಿ. ನಿತ್ಯಾತ್ಮಾ ಸಂಗಕರ್ಮೇಹ ಹಾ, ಹಾ. ಗೋಚರ ಸಾಂಖ್ಯಯೋಗಧೀಃ ನಿತ್ಯಾತ್ಮಾ ಸಂಗಕರ್ಮೇಹ ಗೋಚರ ಸಾಂಖ್ಯಯೋಗಧೀಃ ದ್ವಿತೀಯೇ ಸಾಕು. ಸಾಕು ಕಣಯ್ಯ. ದ್ವಿತೀಯೇ ಸ್ಥಿತಧೀಲಕ್ಷಾ ಪ್ರೋಕ್ತಾ ತನ್ಮೋಹಶಾಂತಯೇ. द्वितीये स्थितधीलक्ष्य प्रोक्ता तन्मोहशान्तये द्वितीये स्थितधीलक्ष्य प्रोक्ता तन्मोहशान्तये द्वितीये स्थितधीलक्ष्य प्रोक्ता तन्मोहशान्तये असक्त्या लोकरक्षायै गुणेष्वारोप्यकर्तृताम्. असत्या लोकरक्षायै गुणेश्वरोऽप्यकर्तृताम् असत्या लोकरक्षायै गुणेश्वरोऽप्यकर्तृताम् असत्या लोकरक्षायै गुणेश्वरोऽप्यकर्तृताम् सर्वेश्वरेवान्यस्योक्ता तृतीये कर्मकार्यता. सर्वेश्वरेवान्यस्योक्ता तृतीये कर्मकार्यता सर्वेश्वरेवान्यस्योक्ता तृतीये कर्मकार्यता सर्वेश्वरेवान्यस्योक्ता तृतीये कर्मकार्यता प्रसंगात् स्वस्वभावोक्तिः कर्मणो कर्मतास्य च. स्वस्वभोक्तिः कर्मणो कर्मतास्य च प्रसंगात् स्वस्वभावोक्तिः कर्मणो कर्मतास्य च प्रसंगात् स्वस्वभावोक्तिः कर्मणो कर्मतास्य च भेदाज्ञानस्य माहात्म्यं चतुर्थाध्याय उच्यते. भेदाज्ञानस्य माहात्म्यं चतुर्थाध्याय उच्यते भेदाज्ञानस्य माहात्म्यं चतुर्थाध्याय उच्यते भेदाज्ञानस्य माहात्म्यं चतुर्थाध्याय उच्यते कर्मयोगस्य सौकर्यं शैघ्र्यं काश्चन तद्विधाः. कर्मयोगस्य सौकर्यं शैघ्र्यं काश्चन तद्विधाः कर्मयोगस्य सौकर्यं शैघ्र्यं काश्चन तद्विधाः कर्मयोगस्य सौकर्यं शैघ्र्यं काश्चन तद्विधाः ब्रह्मज्ञानप्रकारश्च पञ्चमाध्याय उच्यते. ब्रह्मज्ञानप्रकारश्च पञ्चमाध्याय उच्यते ब्रह्मज्ञानप्रकाशश्च पञ्चमाध्याय उच्यते ब्रह्मज्ञानप्रकारश्च पञ्चमाध्याय उच्यते योगाभ्यासविधिर्योगी चतुर्धा योगसाधनम्. योगाभ्यासविधिर्योगी चतुर्धा योगसाधनम् योगाभ्यासविधिर्योगी चतुर्धा योगसाधनम् योगाभ्यासविधिर्योगी चतुर्धा योगसाधनम् योगसिद्धिस्वयोगस्य पारम्यं षष्ठ उच्यते. योगसिद्धिस्वयोगस्य पारम्यं षष्ठ उच्यते योगसिद्धिस्वयोगस्य पारम्यं षष्ठ उच्यते योगसिद्धिस्वयोगस्य पारम्यं षष्ठ उच्यते भक्तभेदः प्रबुद्धस्य श्रैष्ठ्यं सप्तम उच्यते. भक्तभेदः प्रबुद्धस्य श्रैष्ठ्यं सप्तम उच्यते भक्तभेदः प्रबुद्धस्य श्रैष्ठ्यं सप्तम उच्यते भक्तभेदः प्रबुद्धस्य श्रैष्ठ्यं सप्तम उच्यते ऐश्वर्याक्षरयाथात्म्य भगवच्चरणार्थिनाम्. ऐश्वर्याक्षरयाथात्म्य भगवच्चरणार्थिनाम् ऐश्वर्याक्षरयाथात्म्य भगवच्चरणार्थिनाम् ऐश्वर्याक्षरयाथात्म्य भगवच्चरणार्थिनाम् वेद्योपदेयभावानामष्टमे भेद उच्यते. वेद्योपादेयभावानामष्टमे भेद उच्यते वेद्योपादेयभावानामष्टमे भेद उच्यते वेद्योपादेयभावानामष्टमे भेद उच्यते स्वमाहात्म्यं मनुष्यत्वे परत्वं च महात्मनाम्. स्वमाहात्म्यं मनुष्यत्वे परत्वं च महात्मनां
स्वमाहात्म्यं मनुष्यत्वे परत्वं च महात्मनां स्वमाहात्म्यं मनुष्यत्वे परत्वं च महात्मनां विशेषो नवमे योगो भक्तिरूपः प्रकीर्तितः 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 स्वकल्याणगुणानन्त्यकृत्स्नस्वाधीनतामतिः स्वकल्याणगुणानन्त्यकृत्स्नस्वाधीनतामितिः स्वकल्याणगुणानन्त्यकृत्स्नस्वाधीनतामतिः स्वकल्याणगुणानन्त्यकृत्स्नस्वाधीनतामतिः भक्त्युत्पत्तिविवृद्ध्यर्था विस्तीर्णा दशमोदिता भक्त्युत्पत्तिविवृद्ध्यर्था विस्तीर्णा दशमोदिता भक्त्युत्पत्तिविवृद्ध्यर्था विस्तीर्णा दशमोदिता भक्त्युत्पत्तिविवृद्ध्यर्था विस्तीर्णा दशमोदिता एकादशे स्वयाथात्म्यसाक्षात्कारावलोकनम् एकादशे स्वयाथात्म्यसाक्षात्कारावलोकनम् एकादशे स्वयाथात्म्यसाक्षात्कारावलोकनम् एकादशे स्वयाथात्म्यसाक्षात्कारावलोकनम् दत्तमुक्तं विधिप्राप्त्योः भक्त्येकोपायता तथा दत्तमुक्तं विधिप्राप्त्योर्भक्त्येकोपायता तथा दत्तमुक्तं विधिप्राप्त्योर्भक्त्येकोपायता तथा दत्तमुक्तं विधिप्राप्त्योर्भक्त्येकोपायता तथा भक्ते श्रैष्ठ्यमुपायोक्तिरशक्तस्यात्मनिष्ठता भक्ते श्रेष्ठ्यमुपायोक्तिरशक्तस्यात्मनिष्ठता भक्ते अशक्तस्यात्मनिष्ठता भक्ते श्रेष्ठ्यमुपायोक्तिरशक्तस्यात्मनिष्ठता तत्प्रकारास्त्वति प्रीतिर्भक्ते द्वादश उच्यते तत्प्रकारास्त्वति प्रीतिर्भक्ते द्वादश उच्यते तत्प्रकारास्त्वति प्रीतिर्भक्ते द्वादश उच्यते तत्प्रकारास्त्वति प्रीतिर्भक्ते द्वादश उच्यते देहस्वरूपमात्माप्तिहेतुरात्मविशोधनम् देहस्वरूपमात्माप्तिहेतुरात्मविशोधनम् देहस्वरूपमात्माप्तिर्हेतुरात्मविशोधनम् देहस्वरूपमात्माप्तिर्हेतुरात्मविशोधनम् बन्धहेतुर्विवेकश्च त्रयोदश उदीर्यते बन्धहेतुर्विवेकश्च त्रयोदश उदीर्यते बन्धहेतुर्विवेकश्च त्रयोदश उदीर्यते बन्धहेतुर्विवेकश्च त्रयोदश उदीर्यते गुणबन्धविधातेषां कर्तृत्वं तन्निवर्तनम् गुणबन्धविधातेषां कर्तृत्वं तन्निवर्तनम् गुणबन्धविधातेषां कर्तृत्वं तन्निवर्तनम् गुणबन्धविधातेषां कर्तृत्वं तन्निवर्तनम् गतित्रयस्वमूलत्वं चतुर्दश उदीर्यते गतित्रयस्वमूलत्वं चतुर्दश उदीर्यते गतित्रयस्वमूलत्वं चतुर्दश उदीर्यते गतित्रयस्वमूलत्वं चतुर्दश उदीर्यते अचिन्मिश्राद्विशुद्धाच्च चेतनात् पुरुषोत्तमः अचिन्मिश्राद्विशुद्धाश्च चेतनात् पुरुषोत्तमः अचिन्मिश्राद्विशुद्धाश्च चेतनात् पुरुषोत्तमः अचिन्मिश्राद्विशुद्धाश्च चेतनात् अचिन्मिश्राद्विशुद्धाच्च चेतनात् पुरुषोत्तमः व्यापनाद्भरणात् स्वाम्यादन्यः पञ्चदशोदितः व्यापनाद्भरणात् स्वाम्यम् स्वाम्यदन्यः पञ्चदशोदितः व्यापनाद्भरणात् स्वाम्यदन्यः पञ्चदशोदितः व्यापनाद्भरणात् स्वाम्यादन्यः पञ्च व्यापनाद्भरणात् स्वाम्यादन्यः पञ्चदशोदितः देवासुरविभागोक्तिपूर्विका शास्त्रवश्यता देवासुरविभागोक्तिपूर्विका शास्त्रवश्यता देवासुरविभागोक्तिपूर्विका शास्त्रवश्यता
देवासुरविभागोक्तिपूर्विका शास्त्रवश्यता तत्त्वानुष्ठानविज्ञानस्थेम्ने षोडश उच्यते तत्त्वानुष्ठानविज्ञानस्थेम्ने षोडश उच्यते तत्त्वानुष्ठानविज्ञानस्थेम्ने षोडश उच्यते तत्त्वानुष्ठानविज्ञानस्थेम्ने षोडश उच्यते अशास्त्रमासुरं कृत्स्नं शास्त्रीयं गुणतः पृथक् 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 लक्षणं शास्त्रसिद्धस्य त्रिधा सप्तदशोदितम् लक्षणं शास्त्रसिद्धस्य त्रिधा सप्तदशोदितं लक्षणं शास्त्रसिद्धस्य त्रिधा सप्तदशोदितं लक्षणं शास्त्रसिद्धस्य त्रिधा सप्तदशोदितम् ईश्वरे कर्तृता बुद्धिः सत्त्वोपादेयतान्तिमे ईश्वरे कर्तृता बुद्धिः सत्त्वोपादेयतान्तिमे ईश्वरे कर्तृता बुद्धिः सत्त्वोपादेयतान्तिमे ईश्वरे कर्तृता बुद्धिः सत्त्वोपादेयतान्तिमे स्वकर्मपरिणामश्च शास्त्रसारार्थ उच्यते स्वकर्मपरिणामश्च शास्त्रसारार्थ उच्यते स्वकर्मपरिणामश्च शास्त्रसारार्थ उच्यते स्वकर्मपरिणामश्च शास्त्रसारार्थ उच्यते कर्मयोगस्तपस्तीर्थदानयज्ञादिसेवनम् कर्मयोगस्तपस्तीर्थात् तपस्तीर्थदान दानयज्ञादिसेवनं कर्मयोगस्तपस्तीर्थदानयज्ञादिसेवनं कर्मयोगस्तपस्तीर्थदानयज्ञादिसेवनम् ज्ञानयोगो जितस्वान्तैः परिशुद्धात्मनि स्थितिः ज्ञानयोगो जितस्वान्तैः परिशुद्धात्मनि स्थितिः ज्ञानयोगो जितस्वान्तैः परिशुद्धात्मनि स्थितिः ज्ञानयोगो जितस्वान्तैः परिशुद्धात्मनि स्थितिः भक्तियोगः परैकान्तप्रीत्याध्यानादिषु स्थितिः भक्तियोगः परैकान्तप्रीत्याध्यानादिषु स्थितिः भक्तियोगः परैकान्तप्रीत्याध्यानादिषु स्थितिः भक्तियोगः परैकान्तप्रीत्याध्यानादिषु स्थितिः त्रयाणामपि योगानां त्रिभिरन्योन्यसङ्गमः त्रयाणामपि योगानां त्रिभिरन्योन्यसङ्गमः त्रयाणामपि योगानां त्रिभिरन्योन्यसङ्गमः त्रयाणामपि योगानां त्रिभिरन्योन्यसङ्गमः नित्यनैमित्तिकानां च पराराधनरूपिणाम् नित्यनैमित्तिकानां च पराराधनरूपिणां नित्यनैमित्तिकानां च पराराधनरूपिणां नित्यनैमित्तिकानां च पराराधनरूपिणाम् आत्मदृष्टेस्त्रयोप्येते योगद्वारेण साधकाः आत्मदृष्टेस्त्रयोप्येते योगद्वारेण साधकाः आत्मदृष्टेस्त्रयोप्येते योगद्वारेण साधकाः आत्मदृष्टेस्त्रयोप्येते योगद्वारेण साधकाः निरस्तनिखिलाज्ञानो दृष्ट्वात्मानं परानुगम् निरस्तनिखिलाज्ञानो दृष्ट्वात्मानं परानुगम् निरस्तनिखिलाज्ञानो दृष्ट्वात्मानं परानुगम् निरस्तनिखिलाज्ञानो दृष्ट्वात्मानं परानुगम् प्रतिलभ्य परां भक्तिं तयैवाप्नोति तत्पदम् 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 भक्तियोगस्तदर्थी चेत् समग्र ऐश्वर्यसाधकः तदर्थी चेत् तदर्थी चेत् समग्रैश्वर्यसाधकः भक्तियोगस्तदर्थी चेत् समग्रैश्वर्यसाधकः भक्तियोगस्तदर्थी चेत् समग्रैश्वर्यसाधकः आत्मार्थी चेत् त्रयोप्येते तत्कैवल्यस्य साधकाः आत्मार्थी चेत् प्येते आत्मार्थी चेत् त्रयोप्येते तत्कैवल्यस्य साधकाः आत्मार्थी चेत् त्रयोप्येते तत्कैवल्यस्य साधकाः आत्मार्थी चेत् त्रयोप्येते तत्कैवल्यस्य साधकाः ऐकान्त्यं
भगवत्येषां समानमधिकारिणाम् ऐकान्त्यं भगवत्येषां समानमधिकारिणाम् ऐकान्त्यं भगवत्येषां समानमधिकारिणाम् ऐकान्त्यं भगवत्येषां समानमधिकारिणाम् यावत् प्राप्तिपरार्थी चेत् तदेवात्यन्तमश्नुते यावत् प्राप्तिपरार्थी चेत् तदेवात्यन्तमश्नुते यावत् प्राप्तिपरार्थी चेत् तदेवात्यन्तमश्नुते यावत् प्राप्तिपरार्थी चेत् तदेवात्यन्तमश्नुते ज्ञानी तु परमैकान्ती तदा यत्तात्मजीवनः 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 तत्संश्लेषवियोगैककुसुमस्व सुखदुःख सुखदुःखस्तदेकधीः तत्संश्लेषवियोगैकसुखदुःखस्तदेकधीः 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 लब्धात्मा तद्गतप्राणमनोबुद्धीन्द्रियक्रियः भगवद्ध्यानयोगो लब्धात्मा तद्गतप्राणमनोबुद्धीन्द्रियक्रियः लब्धात्मा तद्गतप्राणमनोबुद्धीन्द्रियक्रियः लब्धात्मा तद्गतप्राणमनोबुद्धीन्द्रियक्रियः लब्धात्मा तद्गतप्राणमनोबुद्धीन्द्रियक्रियः निजकर्मादिभक्त्यन्तं कुर्यात् प्रीत्यैव कारितः निजकर्मादिभक्त्यन्तं कुर्यात् प्रीत्यैव कारितः निजकर्मादिभक्त्यन्तं कुर्यात् प्रीत्यैव कारितः निजकर्मादिभक्त्यन्तं कुर्यात् प्रीत्यैव कारितः उपायतां भगवद्ध्यानयोगोक्तिवन्दनस्तुतिकीर्तनैः उपच भगवद्ध्यानयोगोक्तिवन्दनस्तुतिकीर्तनैः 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 लब्धात्मा तद्गतप्राणमनोबुद्धीन्द्रियक्रियः लब्धात् निजकर्मादिभक्त्यन्तं कुर्यात् प्रीत्यैव कारितः लब्धात्मा तत्कृतप्राणमनोबुद्धीन्द्रियक्रियः निजकर्मादिभक्त्यन्तं कुर्यात् प्रीत्यैव कारितः लब्धात्मा तत्कृतप्राणमनोबुद्धीन्द्रियक्रियः निजकर्मादिभक्त्यन्तं कुर्यात् प्रीत्यैव कारितः उपायतां परित्यज्य न्यस्येद्देवेतु तामभीः उपायतां परित्यज्य न्यस्येद्देवेतु तामभीः उपायतां परित्यज्य न्यस्येद्देवेतु तामभीः उपायतां परित्यज्य न्यस्येद्देवेतु तामभीः एकान्तात्यन्तदास्यैककारितस्तत्पदमाप्नुयात् कारितस्तत्पद रतिस्तत्पदमाप्नुयात् रतिस्तत्पदमाप्नुयात् एकान्तात्यन्तदास्यैकारतिस्तत्पदमाप्नुयात् तत्प्रधानमिदं शास्त्रमिति गीतार्थसङ्ग्रहः प्रधानमिदं शास्त्रम् इति गीतार्थसङ्ग्रहः तत्प्रधानमिदं शास्त्रम् इति गीतार्थसङ्ग्रहः तत्प्रधानमिदं शास्त्रम् इति गीतार्थसङ्ग्रहः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः।